ओम रक्ष रक्ष ह्रीं शिवाय स्वाहा ओम नमो भगवता रुद्राय जागरशंताभिजाकशे शिवांगरित्रदान गुरु मालिमुद्री पुरुषं जगतो नमजसात्वागरिशाच्छावदामसे जंभयं सर्वाष्टयातु धान्यः सोयस्ताम्रारुणवुदबभ्रस्व मंगलः ये जयमागं रुद्राभिदो दिक्षु श्रिदा सहस्रजो वैशागं हेड जयमहे अग्रयाय च प्रथमाय च नम आचव च नम शीघ्रयाय च शेभ्याय च नम ऊर्म्याय च वत्सन्याय च नम स्रोतस्याय च द्वेभ्याय च राजाधिराजाय प्रसह्य साहिने नमो वयं वेशवनाय कुर्महे समे कामां कामकामाय मह्यं कमेश्वरो मे श्रवणो ददातु कुबेराय मे श्रवणाय महाराजाय नमः ॐ नमो ज्येष्ठाय जगनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय कामेश्वरो मे श्रवणो ददातु कुबेराय मे श्रवणाय महाराजाय नमः नमो तुन्दुभ्याय च हरण्याय च नमो धिष्णवे च प्रमृताय च नमो दोताय च प्रहृतकाट्याय च नेप्याय च नमः सोद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च वट्याय च नमो वर्षाय च वर्षाय च नमो मेघ्याय च कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः नमः सोमाय च रुद्राय च नमस्ताम्राय च वरुणाय च नमः शङ्गाय च पशुपतय च नमः उग्राय च भीमाय च नमो अग्रवधाय च दूरे वधाय च नमो हन्द्रे च हनीयसे च नमो वृक्षेभ्यो अरिगेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कर मयस्कराय च नमः शिवाय च शिवधराय च नमस्तीर्थ्याय च कुर्याय च नमः पार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च राद्याय च नमः शिष्प्याय च भेन्याय च नमस्य गत्याय च प्रमाह्याय च